अन्वे च बहवः त्यक्त नाना त्यक्तजीविता नानाशास्त्रप्रहरण सर्वे युद्धविशारदा अयनेषु च सर्वेषु यथा भागमवस्थिता भीष्ममेवाभिरक्षिन्तु भवन्तः सर्व एव हि अपर्याप्तं तदस्माकं बलं भीष्माभिरक्षितं पर्याप्तं द्विदमेतेषां बलं भीमाभिरक्षितम् तस्य सञ्जनयन् हर्षं कुरु वृद्धपितामहः सिंहनादं विनोद्योश्च संकं दद्मौ प्रतापवान् ततः शङ्काश्च वैर्यश्च पनवानकगोमुख ततशङ्काश्च वैर्यश्च पणवानकगोमुख सहसैवाभ्यन्यता सशब्दस्तमुलोऽभवत् ततस्येतैर्हक्तय महति स्यन्दने स्थितौ माधवः पाण्डवश्चैव दिव्यौ शङ्खौ प्रदद्मतु ततस्येतैर्हैर्युक्तये महति स्यन्दने स्थितौ माधवः पाण्डवश्चैव दिव्यौ शङ्खौ प्रदद्मतु पाञ्चजन्यं हृषिकेशो देवदत्तं धनञ्जय पौण्ड्रं दद्म महाशङ्कं भीमाकर्मवृकोदर ॐ तत्सदिति श्रीमद्भगवद्गीतां सुपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे अर्जुनविषादयोगो नाम प्रथमोऽध्यायः ॐ शान्ति शान्ति शान्तिः सर्वं श्रीकृष्णार्पणमस्तु धन्यवादः